क्लीङ्कारीं कामरूपिण्यै बीजरूपै नमस्तु ते। चामुण्डा चण्डघाति चैकारि वरदायिनि विचेचा भयदा नित्यं नमस्ते मन्त्ररूपिणीं। धां धीं धूं धुर्जटे पत्नी बां बिं बागधीश्वरी क्रां क्रीं क्रूं कालिका देवी सां सीं सुं मे शुभं कुरु। हुं हुं हुंकाररूपिण्यै जां जं जं भनादिनी भ्रां भ्रीं भ्रूं भैरविभद्रे भवानित्यै नमो नमः। अं टं चं टं तं पं जं सं बिं दुं ऐं गिं धियाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सुं सप्तसदेभ्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिका स्तोत्र मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष्य पार्वतीं। जस्तु कुञ्जिकया देवी इनां सप्तशतिरि पठेत् न तस्य जायते सिद्धि ररन्निरोदनं यथा। श्रीरुद्रयामले गौरीतन्त्रे चण्डीपाठाङ्गे सिद्धकुञ्जिका स्तोत्रं सम्पूर्णम्। हे मा जगदम्बा।